ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात इत्याख्ये कार्यक्रमे पुनरेकवारं भवतां सर्वेषामपि स्वागतम्। मार्च मासः एषः वैश्विकस्तरे अत्यन्तं प्लवपूर्णः अवर्तत। वयं सर्वे स्मरामः यत् भूतकाले कोविड संक्रामक रोग कारणेन दीर्घकालं यावत् सम्पूर्णं विश्वम् अनेकाः समस्यायाः सम्मुखीकृतवत्। अस्माकं सर्वेषामपि अपेक्षा आसीत् यत् कोरोना संकटस्य समाधानानन्तरं विश्वं पुनः नूतनया प्रगतिपथे अग्रेसरं भविष्यति। परं विश्वस्य विभिन्नेषु क्षेत्रेषु सततं युद्धसंघर्षादीनां परिस्थितयः कालक्रमेण अजायन्त। वर्तमाने अस्माकं प्रतिवेशिस्थले एकमासात् भीषणं युद्धं प्रवर्तमानमस्ति। लक्षशः परिवाराणाम् अस्माकं बन्धुबान्धवाः एतेषु देशेषु निवसन्ति, विशिष्य खातिदेशेषु कार्यं कुर्वन्ति। अहं खातिदेशानाम् अत्यन्तं कृतज्ञः अस्मि, यतः ते एतादृशेभ्यः कोट्यधिकेभ्यः भारतीयेभ्यः सर्वविधसहायताः प्रापयन्तः सन्ति। सखायः, यस्मिन् क्षेत्रे सम्प्रति युद्धं चलति तत् क्षेत्रमस्माकं ऊर्जासम्बन्धानाम् आवश्यकतानां बृहत् केन्द्रमस्ति। एतेन कारणेन विश्वे पेट्रोल डीजल इत्यनयोः सङ्कटस्थितिः जायमानास्ति। अस्माकं वैश्विकसम्बन्धाः विभिन्नदेशेभ्यः आप्यमानः सहयोगः अथ विगते वर्षदशके देशस्य यत् सामर्थ्यम् अभिवृद्धमस्ति, एतैः कारणैः भारतम् एतासु परिस्थितिषु सबलतया स्पर्धां कुर्वन्ति। सखायः, निश्चितरूपेण एषः समाह्वानयुतः समयः अस्ति। अहमद्य मन की बात इत्यस्य माध्यमेन सर्वान् देशवासिनः प्रति पुनः आग्रहं करोमि यत् अस्माभिः सम्भूय एतस्मात् समाह्वानात् बहिः आनेतव्यम्। ये जनाः एतस्मिन् विषये अपि राजनीतिं कुर्वन्तः सन्ति, तैः तथा न करणीया। देशस्य 40+ कोटिदेशवासिनां हितैः सम्बद्धः अयं विषयः अस्ति। एतस्मिन् स्वार्थयुतायाः राजनीतेः न किमपि स्थानमस्ति। एतादृशे काले येऽपि जनाः मिथ्याकथनानि प्रसारयन्ति, ते देशस्य महतीं हानिं कुर्वन्ति। अहं सर्वान् देशवासिनः निवेदयामि यत् ते जागरूकाः भवन्तु, मिथ्याकथनैः प्रभाविताः न सन्तु। प्रशासनस्य पक्षतः याः सूचनाः निरन्तरं प्रकाश्यमानाः सन्ति, तासु एव विश्वसन्तु, अथ तस्याम् आप्तसूचनायां विश्वासं कृत्वा एव किमपि कार्याचरणं कुर्वन्तु। प्रतिवारमिव एतस्मिन् पर्याये अपि मम विश्वासः अस्ति यत् यथा वयं देशस्य 40+ कोटिदेशवासिनां सामर्थ्येन प्राक्तनसङ्कटानि पराजितवन्तः, एतस्मिन् क्रमेऽपि वयं सर्वे मिलित्वा एतस्याः कठिनपरिस्थितेः सम्यक्तया बहिः निर्गमिष्यामः। मम प्रियाः देशवासिनः, भारतस्य शक्तिः अत्रत्येषु कोटिशः जनेषु निहिता अस्ति। अद्य मन की बात इत्याख्ये कार्यक्रमे तादृशस्य एव प्रयासस्य विषये वक्तुकामः अस्मि, यः देशवासिनां जनसहभागितायाः भावनां दर्शयति। एषः प्रयासः अस्ति ज्ञानभारतं सर्वेक्षणम् इति। एतस्य सम्बन्धः अस्माकं विशिष्टसंस्कृत्या समृद्धरिक्थेन च अस्ति। एतस्य उद्देश्यम् अशेषे देशे विद्यमानानां पाण्डुलिपीनां विवरणसङ्ग्रहणमस्ति। एतस्मिन् सर्वेक्षणे सहभागितां कर्तुम् एकं माध्यमं ज्ञानभारतम् इत्याख्यः तन्त्रांशः अस्ति। भवतां पार्श्वे यदि काचित् पाण्डुलिपिः अस्ति अथवा तद्विषये किञ्चन अभिज्ञानमस्ति, तर्हि तस्य चित्रं ज्ञानभारतम् इत्यत्र तन्त्रांशे अवश्यं प्रकाशयन्तु। प्रत्येकं प्रविष्टेः सूचनासंरक्षणात् पूर्वं तद्विवरणस्य पुष्टिः अपि क्रियमाणा अस्ति। मम प्रसन्नता अस्ति यत् एतावता सहस्रशः पाण्डुलिपयः जनैः समक्षम् आनीताः सन्ति। उदाहरणरूपेण अरुणाचलप्रदेशस्य नामसाई इत्यस्य चाओ नन्तिसिन्ध लोकाङ्गवर्यः ताई लिप्याः पाण्डुलिपयः उपस्थापिताः सन्ति। अमृतसरतः भाई अमित सिंह राणा इत्यसौ गुरुमुखी लिपिबद्धां पाण्डुलिपिं प्रेषितवान्। एषा अस्माकं विशिष्टया सिक्ख परम्परया पंजाबी भाषया च सम्बद्धा लिपिः अस्ति। कतिपयाः संस्थाः ताडपत्रेषु लिखिताः पाण्डुलिपीः प्रदत्तवत्यः। राजस्थानस्य अभय जैन ग्रन्थालयेन
ताम्रपत्रेषु लिखिताः अतिप्राचीनाः पाण्डुलिपयः प्रेषिताः। तत्रैव लद्दाखतः हैमिस् मोनेस्ट्री इत्यनेन तिब्बती भाषायां बहुमूल्यपाण्डुलिपीनां विवरणम् उपलब्धं कारितम्। अत्र अहं कतिपयानि उदाहरणानि उपस्थापितवान्। एतत् सर्वेक्षणं जून मासस्य मध्यावधिं यावत् प्रवर्तयिष्यते। भवतः सर्वान् प्रति मम आग्रहः अस्ति यत् स्वसंस्कृत्या सम्बन्धान् पक्षान् पुरस्कुर्वन्तु अथ तान् प्रसारयन्तु इति। मम प्रियाः देशवासिनः, भारतं विश्वस्य सर्वतः युवदेशः अस्ति। देशस्य युवशक्तिः यदा राष्ट्रनिर्माणेन संयुक्ता भवति तदा महती सहायता भवति। राष्ट्रनिर्माणस्य एतस्य दायित्वस्य निभालने विशिष्टां भूमिकां निभालयति अस्माकं युवभारतम् अर्थात् माय भारत इत्याख्यं संघटनम्। एतत् संघटनं देशस्य युवानः विभिन्नप्रकारकैः संवर्धनात्मकैः क्रियाकलापैः योजयति। अनतिचिरमेव माय भारत इति संघटनद्वारा बजेट् क्वेस्ट इत्याख्यस्य कार्यक्रमस्य आयोजनं कृतम्। एतस्य उद्देश्यं समग्र देशस्य युवजनान् अर्थसङ्कल्पगत प्रक्रिया नीतिनिर्माणेन च सह संयोजनम् आसीत्। एतेन सम्बद्धायां प्रश्नमञ्चस्पर्धायां समग्र देशात् प्रायः 12 लक्ष युवानः सहभागितां कृतवन्तः। प्रश्नमञ्चस्पर्धायाः अनन्तरं प्रायः 60,000 प्रतिभागिनः निबन्धप्रतियोगितायै चिताः आसन्। तेषु कतिपयानां निबन्धानां पठनावसरम् अहमपि अवाप्तवान्। एतैः ज्ञायते यन्मम युवसहयोगिनः देशस्य विकासे स्वकं योगदानं दातुं कियन्तः तत्पराः सन्ति। तेलङ्गाना राज्यस्य सूर्यापेटतः कोटला रघुवीर रेड्डीः, उत्तरप्रदेशस्य बाराबंकीतः सौरभ बैसवारः अथ च बिहारस्य गोपालगञ्जतः सुमितकुमारः कृषककल्याण सम्बद्धेषु विषयेषु लिखितवन्तः। पंजाब राज्यस्य मोहालीतः आंचल अथ च ओडिशा राज्यस्य केन्द्रपाड़ातः ओमप्रकाश रथश्च महिलानां नेतृत्वे विकासगाथा वर्धनपरान् विभिन्न प्रकल्पगतान् स्वविचारान् लिखितवन्तौ। हरियाणा राज्यस्य यमुना नगरतः प्रथम बरार इत्यसौ अलिखत् यत् हरितं स्वच्छं च भारतमेव समृद्ध भारतस्य मार्गरूपमस्ति। अनेन तदीयस्य गंभीरचिन्तनस्य ज्ञानं भवति। दिल्ली प्रदेशस्य शंख गुप्ता इत्यसौ परामृष्टवान् यत् ग्रामीणक्षेत्रेषु खेलप्रतिभानाम् अभिज्ञानार्थम् इतोप्यधिकाः प्रयासाः करणीयाः। अस्माकं युवसहयोगिनः कौशलविकासे अथ व्यापारसौविध्येऽपि निजविचारान् अभिव्यक्तवन्तः। अहं तेषां सर्वेषामपि यूनां प्रशंसनं करोमि ये स्वविचारान् प्रेषयन्तः सन्ति। एते विचाराः देशस्य संवर्धने अत्यन्तं महत्वपूर्णाः सन्ति। मम प्रियाः देशवासिनः, समस्तदेशस्य क्रिकेट् क्रीडा प्रेमिणां कृते अयं मासः अतीव उत्साहपूर्णः ऊर्जासमन्वितश्च वर्तते। यदा भारतदेशेन 2020 विश्वचषक प्रतियोगितायाम् ऐतिहासिको विजयः अर्जितः तदा सम्पूर्णदेशे प्रमोदस्य लहरी प्रसृता। स्वकीयदलस्य एतस्यां विशिष्टसफलतायां वयं सर्वे गर्वान्विताः स्मः। गतमासस्य अन्ते कर्णाटकराज्यस्य हुबलीनगरे एका अतीव रोचका स्पर्धा दृष्टा। एतां स्पर्धां विजित्य जम्मूकश्मीरस्य क्रिकेट् वृन्देन रणजी वैजयन्ती समर्जिता। सर्वथा हर्षकरः विषयोऽयं यत् प्रायः 7 दशकानां दीर्घकालिक प्रतीक्षायाः अनन्तरम् एतेन दलेन प्रथमवारं रणजी उपलब्धिः प्राप्ता। एषा अभूतपूर्व सफलता क्रीडकानाम् अनेकेषां वर्षाणां निरन्तरप्रयासानां परिणामभूता अस्ति। दलस्य नायकः पारस डोगरा अद्भुतं कौशलं प्रदर्शितवान्। स्वनेतृत्वे विजितायां स्पर्धायामसौ विशिष्टं योगदानं कृतवान्। अद्य देशे कश्मीरस्य युवानः कन्दुकक्षेपकस्य आकिब नबी इत्यस्य प्रदर्शनस्य अपि चर्चा भवति, येन अस्मिन् रणजी सत्रे 6 संख्याकाः क्रीडकाः लक्ष्यीकृताः। एतेन विजयेन दलस्य क्रीडकाः, प्रशिक्षकाः तथा च जम्मूकश्मीरस्य नागरिकाः अतीव रोमाञ्चिताः सन्ति। क्रिकेट् क्रीडाङ्गणे एतेन उत्कृष्टप्रदर्शनेन तत्रत्यानां यूनां मध्ये क्रीडां प्रति उत्साहः इतोपि अभिवृद्धः जातः। आगामिनि काले एषा सफलता अनेकान् युवकान् क्रीडाक्षेत्रं प्रति प्रेरयिष्यति। जम्मूकश्मीरस्य जनेषु क्रीडाः आश्रित्य विशेषः कर्षणम् उत्साहः वा अवर्तत। अहं प्रसन्नोऽस्मि
यदधुना एषः प्रदेशः विशिष्टक्रीडानाम् आयोजनस्थलत्वेन अपि विकस्यमानमस्ति। खेलो इंडिया विंटर गेम्स इत्येतेभ्यः गुलमर्गस्थलं पूर्वमेव स्वीयम् अभिज्ञानं निर्मितवत्। पदकन्दुकसदृशाः क्रीडाः अपि अत्रत्यानां यूनां मध्ये अतीव प्रियाः सन्ति। आशां करोमि यत् आगामिनि काले जम्मू कश्मीरस्य क्रीडकानां क्रमः एषः एवं प्रकारेण सततं प्रवर्तेत। मम प्रियाः देशवासिनः, अहं प्रायेण वदामि यः खेलिष्यति सः विकसिष्यति। इदं दृष्ट्वा मे अतीव सन्तोषः जायते यदस्माकं देशस्य युवानः सम्प्रति ताः अपि क्रीडाः सोत्साहं स्वीकुर्वन्ति, याः पूर्वं तावत् लोकप्रियाः न आसन्। उत्तरप्रदेशस्य प्रतिभाशाली धावकः गुलवीर सिंहः ईदृश्याम् एव एकस्यां क्रीडायां चमत्कारं कृतवान्। सः कतिपयसप्ताह पूर्वमेव न्यूयॉर्क सिटी हाफ मैराथन इति स्पर्धायां तृतीयं स्थानं प्राप्य इतिहासमरचयत्। सः एकहोरातः अल्पकाले एव अर्धमैराथन इति पूरिता प्रथमः भारतीयः धावकः अभवत्। पुत्री अनाहत सिंह नाम्नी स्क्वैश क्रीडिका स्क्वैश ऑन फायर ओपन इति महत्वपूर्णम् अन्ताराष्ट्रियं विजयोपाधिं स्वनाम्नि कृतवती। केवलं 17 वर्षीय वयसि सा एनां सफलतां प्राप्तवती। अनेन सहैव सा PSA वर्ल्ड रैंकिंग इत्यस्मिन् शीर्ष 20 स्थानेषु स्थानं प्राप्नुवन्ति। कनिष्ठतमा एशिया महिला क्रीडिका अभवत्। अहम् अस्मिता एथलेटिक्स लीग इत्यस्मिन् विषये अपि सूचनामलभे। मार्च मासस्य 8 दिनाङ्के अस्मिन् महिला दिवसस्य उपलक्ष्ये अनेकेषां क्रीडास्पर्धानां भव्यायोजनम् अभवत्। क्रीडायामस्यां प्रायः 1,200,000 पुत्र्यः भागं गृहीतवत्यः। एतद् दृष्ट्वा आनन्दः अनुभूयते यत् भारतस्य नारी शक्तिः देशे जायमाने अस्मिन् क्रीडास्वरूप परिवर्तने मुख्यां भूमिकां निर्वहति। सखायः, मम सर्वदा एषः आग्रहः अस्ति यत् भवन्तः सर्वे स्वकीये शारीरिक योग्यतायाम् अवश्यं ध्यानं दद्युः। अन्ताराष्ट्रिय योग दिवसस्य आयोजने अधुना 100 दिनेभ्यः अपि न्यूनः समयः अवशिष्टः अस्ति। अशेषे हि विश्वे योगं प्रति आकर्षणमपि निरन्तरं वर्धते। अफ्रीका देशस्य जिबूती मध्ये अल्मिस् महोदयः स्वकीयस्य अरविन्द योग केन्द्रस्य माध्यमेन योगवर्धापनं करोति। सः अत्रत्येषु कतिपयेषु अन्येषु स्थानेषु अपि जनान् योगं शिक्षयति। भवत्सु अनेके जनाः इंस्टाग्राम विषय निर्मातुः युवराज दुआ इत्यस्य लिखित संदेशे मम प्रत्युत्तरं दृष्ट्वा टिप्पणीं कृतवन्तः। सः मां प्रार्थितवान् आसीत् यत् अहं तस्य पितरं शर्करा सेवनं न्यूनं कर्तुं वदेम। अहं प्रसन्नोऽस्मि यन् मम अनुरोधस्य तस्य पितुः उपरि सकारात्मकः प्रभावः अभवत्। अहं युष्मान् सर्वान् अपि प्रार्थये यत् भवन्तः अपि शर्करा सेवनं न्यूनं कुर्वन्तु। यथा मया पूर्वमपि उक्तम्, अस्माभिः खाद्यतैलस्य उपयोगे अपि 10% कर्तनं करणीयम्। एतैः लघुप्रयासैः भवन्तः मेदोरोगेण तथा जीवनशैलीजन्य रोगैः मुक्ताः भविष्यन्ति। मम प्रियाः देशवासिनः, एकः प्राचीनः आभाणकः अस्ति, करत करत अभ्यास के जडमत होत सुजान। अर्थात यदा वयं निरन्तरम् अभ्यासं कुर्मः तदा वयमधिकां बुद्धिमत्तां प्राप्नुमः। जनाः अपि तदा एव श्रेष्ठं शिक्षन्ते यदा तेषां सक्रियं सहभागित्वं भवति। मया बेंगलुरु नगरे शिक्षया सह सम्बद्धः एकः अनुपमः प्रयासः ज्ञातः। तत्र एकं दलं प्रयोग इंस्टिट्यूट ऑफ एजुकेशन रिसर्च इति प्रकल्पं चालयति। अस्य समूहस्य विशेषं ध्यानं शोधपरियोजनासु अस्ति। एषः समूहः विद्यालयस्तरे विज्ञानशिक्षां लोकप्रियां कर्तुं संलग्नः अस्ति। तैः अन्वेषण इति नाम्ना एकः प्रयोगः कृतः, येन 9मीतः 12शी कक्षा पर्यन्तम् अधीयानाः छात्राः रसायनशास्त्रे, भूविज्ञाने, स्वास्थ्यक्षेत्रे च नवाचारं कर्तुम् अवसरं प्राप्नुवन्ति। अनेन छात्रेभ्यः शोधस्य उत्तमः अनुभवः प्राप्यते, सहैव स्वपरियोजनानां प्रकाशनाय मञ्चः अपि लभ्यते। सखायः, परीक्षा पर चर्चा इति कार्यक्रमावधौ केचन छात्राः माम् उक्तवन्तः यत् ते विज्ञानं पठितुमिच्छन्ति, किन्तु तस्मात् भीताः अपि सन्ति। अस्यां दिशि प्रयोग इति दलस्य प्रयासः अतीव प्रशंसनीयः अस्ति। एषः उपक्रमः छात्रेभ्यः विज्ञानेन सह योक्तुं
तथा प्रयोगात्मकं किमपि दर्शयितुम् अवसरं ददाति। यदा वयं स्वयं किमपि कृत्वा पश्यामः तदा तस्मिन् विषये जिज्ञासा रुचिश्च उत्पद्यते। कः जानाति यदेतेषु युवमित्रेषु एव कश्चित् आगामिकालस्य महान् वैज्ञानिको भवेत्। सखायः शिक्षायाः माध्यमेन अतीतस्य संरक्षणं भविष्यस्य निर्माणं च कर्तुं नगा समुदायः अपि प्रयासं करोति। अस्य समुदायस्य जनाः स्वकीयां जनजातीय परम्परां बहु सम्मानयन्ति। ते अस्मिन् गर्वं तु कुर्वन्ति एव, सहैव स्वकीयं दृष्टिकोणमपि आधुनिकं कुर्वन्ति। नगा जनजातिषु मोरुङ्ग लर्निङ्ग् इति एका पारम्परिका व्यवस्था आसीत्। अस्मिन् वृद्धाः स्वानुभवैः युवान् पारम्परिकज्ञानम्, इतिहासं, जीवनकौशलं च शिक्षयन्ति स्म। कालेन एषा व्यवस्था अधुना मोरुङ्ग कान्सेप्ट् आफ् एडुकेशन् इति रूपेण परिवर्तिता अस्ति। अनेन माध्यमेन बालकानां गणितविज्ञानविषयेषु रुचिः उत्पद्यते। अस्मिन् समुदायस्य वृद्धाः तेभ्यः कथाः, लोकगीतानि, पारम्परिकक्रीडाभिश्च सह जीवनकौशलानि शिक्षयन्ति। इत्थमस्माकं नागालैण्ड् राज्यं स्वकीयां सांस्कृतिकदायं रक्षन् बालकानां शिक्षाम् अग्रे नयति। यदि भवन्तः अपि स्वक्षेत्रे ईदृशान् प्रयासान् जानन्ति तर्हि मह्यम् अवश्यं सूचयन्तु। मम प्रियाः देशवासिनः, देशस्य अनेकेषु भागेषु ग्रीष्मर्तोः आरम्भः अभवत्। अर्थात् अयं समयः जलसंरक्षणस्य स्वसङ्कल्पं पुनरुच्चारयितुमस्ति। विगतेषु 11 वर्षेषु जलसञ्चयाभियानेन जनाः अतीव जागरूकाः अभवन्। अस्य अभियानस्य अन्तर्गतं देशे प्रायः 50 लक्षाधिकाः कृत्रिम जलसञ्चय संरचनाः निर्मिताः सन्ति। ग्रामे ग्रामे अधुना सामुदायिकस्तरे जलसङ्कटस्य निवारणाय प्रयासाः भवन्ति इति दृष्ट्वा महदानन्दः भवति। कुत्रचित् पुरातन तडागानां स्वच्छता जायते, कुत्रचित् वर्षाजलस्य सञ्चयाय प्रयासाः क्रियन्ते। अमृतसरोवराभियानस्य अन्तर्गतमपि देशे प्रायः 70,000 अमृतसरोवराः निर्मिताः। वर्षर्तोः पूर्वमेव एतेषां सरोवराणां स्वच्छता अपि आरब्धा। अद्य अहं कानिचित् प्रेरकाणि उदाहरणानि अपि वक्तुमिच्छामि। एतानि उदाहरणानि कथयन्ति यत् जनसहभागितया जलसंरक्षणस्य कार्यं कियत् व्यापकं भवति। सखायः, त्रिपुराराज्यस्य जम्पुई पर्वतेषु स्थितः वाङ्मून् ग्रामः समुद्रतलात् 3,000 फीट् परिमाणात्मकायामुन्नतौ अस्ति। अयं ग्रामः गम्भीरं जलसङ्कटम् अनुभवति स्म। ग्रीष्मकाले ग्रामीणाः जलार्थं सुदूरप्रदेशं गच्छन्ति स्म। अन्ततो गत्वा ग्रामवासिनः वर्षायाः प्रत्येकं बिन्दुं सङ्ग्रहीतुं निश्चयं कृतवन्तः। अद्य वाङ्मून् ग्रामस्य प्रायः प्रत्येकस्मिन् गृहे रूफ्टाप् रेन् वाटर् हार्वेस्टिङ्ग् सिस्टम् इति स्थापितमस्ति। यः ग्रामः कदाचित् जलाभावेन त्रस्तः आसीत्, सः अधुना जलसंरक्षणस्य एकं प्रेरकं निदर्शनम् अभवत्। सखायः, ईदृशः एव एकः अनुपमः प्रयासः छत्तीसगढस्य कोरिया जनपदेऽपि दृष्टः। अत्रत्यैः कृषकैः एकस्मिन् सरलं किन्तु प्रभावशाली विचारमाधृत्य कार्यं कृतम्। अत्रत्याः कृषकाः स्वक्षेत्रेषु लघूनि रिचार्ज कुण्डानि, शोषकगर्तानि च निर्मितवन्तः, येन वर्षाजलं कृषिक्षेत्रेषु एव स्थितं शनैः शनैः भूमिं गन्तुं च आरब्धम्। अद्य अस्मिन् क्षेत्रे 12 शताधिकाः कृषकाः इमं प्रतिरूपं स्वीकृतवन्तः। ग्रामस्य भूजलस्तरः उत्तमः अभवत्। तथैव तेलंगाना राज्यस्य मंचेरियाल जनपदस्य मुधिगुंटा ग्रामे अपि जनाः सम्भूय जलसमस्यां निवारितवन्तः। ग्रामस्य 400 परिवारैः स्वगृहेषु शोषकगर्तानि निर्मितानि। ते जलसंरक्षणं च जनान्दोलनं कृतवन्तः। अनेन ग्रामस्य भूजलस्तरः उत्तमः अभवत्। सहैव प्रदूषित जलेन जायमानाः रोगाः अपि न्यूनाः अभवन्। मम प्रियाः देशवासिनः, अस्माकं धीवर भ्रातरः भगिन्यश्च केवलं समुद्रस्य योद्धारः एव न सन्ति, अपितु ते आत्मनिर्भर भारतस्य सुदृढाः आधारशिलाः अपि सन्ति। ते सूर्योदयात् पूर्वमेव समुद्रस्य ऊर्मिभिः सह युध्यन्तः स्वपरिवारेण सह देशस्य अर्थव्यवस्थां सुदृढां कर्तुं संलग्नाः भवन्ति। ईदृशानां श्रमजीवीनां धीवराणां जीवनमध्ये अनेकधा सरलं क्रियते। कामं पत्तनानां विकासः स्यात्, धीवराणां कृते जीवनाभिरक्षा वा। अनेके उपक्रमाः तेषां कृते सहायकाः सन्ति।
वयं जानीमः यत् समुद्रे ऋतुस्वभावः तेषां गतिविधीन् बहु प्रभावयति। एतद्दृष्ट्वा प्रविधिमाध्यमेनापि तेषां पूर्णसाहाय्यं क्रियते। मह्यमतीव प्रसन्नता अस्ति यदेतैः प्रयासैः अस्माकं मत्स्यपालनक्षेत्रं न केवलं समृद्धं भवति, अपि तु नवीनं किमपि कर्तुम् उत्साहमपि ददाति। अद्य मत्स्यपालने समुद्रशैवालक्षेत्रे च नवाचाराः भवन्ति। अस्माकं मत्स्यजीवी बान्धवाः आत्मनिर्भराः जायन्ते। ओडिशा राज्यस्य सम्बलपुरस्य सुजाता भूय्या वर्या एका गृहिणी आसीत्, किन्तु सा नवीनं किमपि कृत्वा परिवारस्य साहाय्यं कर्तुमिच्छति स्म। अतः सा कतिपयवर्षेभ्यः पूर्वं हीराकुण्डजलाशये मत्स्यपालनम् आरब्धवती। आरम्भिकदिवसाः सरलाः न आसन्। ऋतौ जायमानानि परिवर्तनानि, मत्स्यानां खाद्यव्यवस्था, गृहस्य दायित्वैः सह सन्तुलनं च अनेकाः अवधानाः आसन्, किन्तु तस्याः धैर्यम् अविचलम् आसीत्। केवलं 2-3 वर्षेषु सा स्वप्रयासम् एकस्मिन् सफले व्यापारे परिवर्तितवती। अद्य तस्याः साफल्यं समुदायस्य महिलानां कृते आशायाः नूतनज्योतिरस्ति। सखायः लक्षद्वीपस्य मिनिकॉयस्य हाव्वा गुलजार महोदयायाः कथा अस्माकं मातॄणां भगिनीनाम् अद्भुतां सङ्कल्पशक्तिं समक्षमानयति। वस्तुतः सा एकं मत्स्य संस्करण घटकं चालयति स्म, किन्तु सा चिन्तितवती यत् यदि शीतभाण्डागारं भवेत् तर्हि सा अधिकं श्रेष्ठं कार्यं कर्तुं शक्नोति। अतः सा शीतभाण्डागारं स्थापयितुं निश्चयं कृतवती। अद्य एतदेव तस्याः शक्तिः अभवत्। साम्प्रतं सा अधिकव्यवस्थितरूपेण व्यवसायं कर्तुं पारयति। सखायः देशे अद्य सर्वत्र ईदृशाः प्रयासाः भवन्ति ये प्रेरकाः सन्ति। बेलगावी नगरस्य शिवलिङ्गसतप्पा हुद्दार महोदयः पारम्परिककृषितः पृथक् मार्गं चितवान्। सः तडागक्षेत्रमिति निर्मितवान्। अस्य व्यापारस्य कृते सः प्रशिक्षणमपि प्राप्तवान्। अधुना सः स्वतडागात् मत्स्यानां विक्रयेण उत्तमं धनार्जनं करोति। तत्रैव सामुद्रिकशैवाल इत्यस्य आवश्यकतां दृष्ट्वा अनेके जनाः सामुद्रिकशैवालस्य कृषिमपि आरब्धवन्तः। अस्य सः महान् लाभमपि प्राप्नोति। अहं पुनः एकदा मत्स्यपालनक्षेत्रेण सम्बद्धान् सर्वान् जनान् श्लाघे। अस्माकम् अर्थव्यवस्थायाः सशक्तीकरणाय तेषां प्रयासः अतीव प्रशंसनीयः अस्ति। मम प्रियाः देशवासिनः, यदा समाजः स्वयं पुरतः आगच्छति तदा लघ्वः प्रयासाः अपि महतः परिवर्तनस्य आधारशिलाः भवन्ति। अस्माकं देशस्य विभिन्नभागेषु ईदृशानि अनेकानि उदाहरणानि सन्ति यानि अस्मान् इदमेव शिक्षयन्ति। अचिरमेव उत्तरप्रदेशस्य वाराणस्याम् एकः प्रेरकः प्रयासः दृष्टः। तत्र एकस्यां होरायामेव 51,000,200,000 पादपाः रोपिताः। नूतनं च गिनीस् वर्ल्ड रिकॉर्ड इति निर्मितम्। अस्य प्रयासस्य विशेषं तु एतदासीत् यत् सहस्रशः जनाः सहैव युक्ताः अभवन्। छात्राः, सैनिकाः, स्वयंसेवी संघटनानि, विभिन्नाः संस्थाः सर्वे मिलित्वा एतत् कार्यं कृतवन्तः। जनसहभागितायाः एतदेव स्वरूपम् एकं वृक्षं मातुर्नाम इति अभियाने अपि दृश्यते। अस्य अभियानस्य अन्तर्गतं देशव्यापि कोटिशः वृक्षाः रोपिताः सन्ति। सखायः नागालैण्ड राज्यस्य चिजामी ग्रामादपि एकः प्रेरकः प्रयासः समक्षमागतः अस्ति। चिजामी ग्रामस्य महिलाः मिलित्वा 50-तः अधिकानां प्रकाराणां पारम्परिकबीजानां संरक्षणं कुर्वन्ति। एतानि बीजानि एकस्मिन् सामुदायिकबीजकोशे संरक्षितानि क्रियन्ते, यं ग्रामस्य महिलाः एव चालयन्ति। अस्मिन् तण्डुलाः, क्षुद्रधान्यानि, मक्का, द्विदलानि, शाकानि, अनेकविधाः औषधयः च सन्ति। एषः तादृशः प्रयासः अस्ति यस्मिन् ज्ञानमपि सुरक्षितमस्ति, परम्परा अपि जीवति, आगामि वंशेभ्यश्च सुदृढः आधारः अपि निर्मितो भवति। सखायः अद्य यदा जगदिदं जलवायु परिवर्तन सदृशं समाह्वानं साक्षात्करोति तदा एते प्रयासाः अस्मान् एतत् दर्शयन्ति यत् समाधानं न सदा दूरं भवति। बहुषु कालेषु अस्माकं स्वकीयं पारम्परिकं ज्ञानं, सामुदायिकप्रयत्नाश्च अस्मभ्यं दृढतमं मार्गं दर्शयन्ति। मम प्रियाः देशवासिनः, अद्य भवन्तः देशस्य कमपि लघु महत्वा नगरं गमिष्यन्ति।
तर्हि भवन्तः नूनमेकं परिवर्तनं द्रक्ष्यन्ति। भवन्तः बहुसंख्यकानां गृहाणां छदिषु सौरोर्जापटलानि स्थापितानि द्रक्ष्यन्ति। कतिपयवर्षपूर्वं यावत् एतानि केवलं केषुचिदेव गृहेषु दृश्यते स्म, किन्तु अद्य पीएम सूर्यगृह निःशुल्क विद्युत योजना इत्यस्य प्रभावः देशस्य सर्वेषु कोणेषु दृश्यते। अस्याः योजनायाः कारणात् गुजरात राज्यस्य सुरेन्द्रनगर जनपदस्य पायल मुंजपारा इत्यस्याः जीवनम् अत्यन्तं परिवर्तितम् अभवत्। सा सूर्यपहल इत्यस्य माध्यमेन सौरोर्जा प्रौद्योगिक्याः प्रशिक्षणं प्राप्तवती, तथा च चतुर्मासात्मके सोलर पीवी टेक्नीशियन इत्यस्य पाठ्यक्रमे पूर्णतां प्राप्तवती। अधुना सा कुशल सौर तंत्रज्ञा जाता अस्ति। पायल अधुना सौर उद्यमिनी रूपेण स्वकीयं परिचयं निर्माति। सा समीपस्थेषु जनपदेषु सौर छदि स्थापन कार्यं करोति। तेन च सा प्रतिमासं सहस्रशः रूप्यकाणाम् आयं प्राप्नोति। सखायः मेरठ नगरस्य अरुणकुमारः अपि अधुना स्वप्रदेशे ऊर्जादाता जातः अस्ति। नातिचिरमेव दिल्ली नगरे आयोजिते कार्यक्रमे अरुणकुमारः सहभागित्वं कृतवान्, स्वानुभवान् चापि अभिव्यक्तवान्। तेन उक्तं यत् सः न केवलं विद्युत् व्ययस्य रक्षणं करोति, अपितु स्वस्य अतिरिक्तां विद्युत् विक्रीणाति अपि। सखायः जयपुर नगरस्य मुरलीधरस्य सफलता अपि तथैव प्रेरणादायिनी अस्ति। पूर्वं तस्य कृषिः शिलातैलोत्तोलनोपकरणे आश्रिता आसीत्, यस्मिन् प्रतिवर्षं सहस्रशः रूप्यकाणां व्ययः भवति स्म। यदा तेन सौरतोलनोपकरणं स्वीकृतं तदा तस्य कृषेः पद्धतिः एव परिवर्तिता। अधुना तस्य ईन्धनस्य चिन्ता नास्ति, सेचनं समये भवति, तथा च तस्य वार्षिकः आयः अपि वर्धितः अस्ति। सर्वाधिकं महत्वपूर्णं यत् अधुना तस्य परिवारः स्वच्छोर्जया सह उत्तमं जीवनं यापयति। सखायः पीएम सूर्यगृह निःशुल्क विद्युत् योजना इत्यस्य लाभः उत्तरपूर्व प्रदेशेषु अपि प्राप्यते। त्रिपुरा राज्ये रियांग जनजातेः अनेकाः एतादृशाः ग्रामाः आसन् यत्र विद्युत् समस्या आसीत्। अधुना सौर लघुजाल प्रणालिका माध्यमेन तेषां गृहेषु प्रकाशः विद्यते। तत्र बालकाः अधुना सायंकालात् परमपि अध्ययनं कर्तुं शक्नुवन्ति। जनाः स्वस्य चलदूरभाषान् विद्युत् शक्तियुतान् कर्तुं समर्थाः भवन्ति। ग्रामस्य सामाजिक जीवनमपि परिवर्तितमस्ति। सखायः देशे सौर ऊर्जा क्रान्तेः एतादृशानि न जाने कतिपयानि उदाहरणानि सन्ति। भवन्तः अपि अस्यां क्रान्तौ सम्मिलन्तु, अन्यानपि संयोजयन्तु। मम प्रियाः देशवासिनः, मन की बात इत्यस्य कृते मया प्रतिमासं देशस्य विभिन्नेभ्यः प्रदेशेभ्यः बहवः सन्देशाः प्राप्यन्ते। एतेषां सन्देशानां माध्यमेन इदमपि ज्ञायते यत् दूरवर्तिषु क्षेत्रेषु स्थिताः जनाः एतत् कार्यक्रमं कियता उत्साहेन शृण्वन्ति। यदा अहं भवतां परामर्शान् पठामि तदा मया प्रतीयते यत् एषः केवलं कार्यक्रमः एव नास्ति, अपितु अस्माकं सर्वेषां संयुक्तसंवादः अभवत्। भवतां विचाराः, भवताम् अनुभूतयः अस्य कार्यक्रमस्य निरन्तरं परिवर्धनाय प्रेरयन्ति। भवन्तः स्वचतुर्दिक्षु विद्यमानाः प्रेरणादायकाः कथाः एवमेव अनारतं प्रेषयन्तु, संविभजनं कुर्वन्तु। एवं भवितुमर्हति यत् भवतां कश्चित् लघु प्रयत्नः अन्यस्य कस्यचित् जीवने महत् परिवर्तनं जनयेत्, कस्यचित् अग्रे गन्तुं नूतनं साहसं दद्यात्। एषा एव तु रेडियो इति श्रव्य प्रसार माध्यमस्य वास्तविकी शक्तिरस्ति। एषा देशस्य विभिन्नेषु कोणेषु स्थितानां जनानां विचारान्, भावनाश्च एकत्र संयोजयति। आगामि मासे पुनः मिलामः, केषाञ्चन कैश्चित् नूतनैः प्रेरक व्यक्तित्वैः सह, कैश्चित् तादृशैः प्रयासैः सह ये अस्मभ्यम् अग्रे गन्तुं नूतनम् ऊर्जसं दास्यन्ति। तावत् पर्यन्तं भवन्तः स्वस्य स्वपरिवारस्य च यथोचितं निभालनं कुर्वन्तु। स्वस्थाः सन्तु, सुखिनः सन्तु। बहुशः धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।